संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने षष्ठी विभक्ति रूपों का अभ्यास किया। इस पाठ में भी षष्ठी विभक्ति के बारे में और जानकारी प्राप्त करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषाम् अपि हार्दं स्वागतम्। पूर्वतन पाठे वयं षष्ठी विभक्तेः रूपाणि ज्ञातवन्तः, अभ्यासमपि कृतवन्तः। इदानीं तेषां रूपाणां पुनः स्मरणं कुर्मः। यथा ग्रामः शब्दः अस्ति, षष्ठी विभक्तेः एकवचनरूपं ग्रामस्य, बहुवचनरूपं ग्रामाणां। नटः नटस्य, नटानां। लेखकः लेखकस्य, लेखकानाम्। इदानीं कोष्टकस्य साहाय्येन केषाञ्चित् शब्दानां षष्ठी विभक्ति रूपाणाम् अभ्यासं कुर्मः। यथा अहं शब्दं वदामि, भवन्तः षष्ठी विभक्ति रूपाणि वदन्तु। वृक्षः वृक्षस्य, वृक्षाणां। वदन्तु। वृक्षस्य, वृक्षाणां। गायकः गायकस्य, गायकानां। रक्षकः रक्षकस्य, रक्षकानां। सैनिकः सैनिकस्य, सैनिकानां। सचिवः सचिवस्य, सचिवानां। एते नपुंसकलिङ्गशब्दाः। पत्रं पत्रस्य, पत्राणां। पुस्तकं पुस्तकस्य, पुस्तकानां। मन्दिरं मन्दिरस्य, मन्दिराणां। सूत्रं सूत्रस्य, सूत्राणां। पुष्पं पुष्पस्य, पुष्पाणाम्। एवमेव स्त्रीलिङ्गशब्दानाम् अपि षष्ठी विभक्तिरूपाणाम् अभ्यासं कुर्मः। शाखा शाखायाः, शाखानां। वदन्तु। शाखायाः, शाखानां। लता लतायाः, लतानां। गायिका गायिकायाः, गायिकानां। माला मालायाः, मालानाम्। अध्यापिका अध्यापिकायाः, अध्यापिकानाम्। ईकारान्त शब्दाः सन्ति, तेषामपि रूपाणाम् अभ्यासं कुर्मः। नर्तकी नर्तक्याः, नर्तकीनां। नर्तक्याः, नर्तकीनां। सूची सूच्याः, सूचीनां। राज्ञी राज्ञाः, राज्ञीनां। राज्ञ्याः, राज्ञीनां। राज्ञाः, राज्ञीनां। जननी जनन्याः, जननीनां। भगिनी भगिन्याः, भगिनीनां। पुनः वदन्तु। भगिन्याः, भगिनीनां। समीचीनं। भवन्तः रूपाणि सम्यक् जानन्ति। यदा सम्बन्धं वदामः तदा षष्ठी विभक्तेः प्रयोगं कुर्मः। इदानीं
भवन्तः वाक्यानि वदन्तु यत्र षष्ठी विभक्तिः भवति। भवती वदतु। अस्माकं विद्यालयस्य नाम केन्द्रीयविद्यालयः। भानोः मयूखाः प्रखराः। लतायाः पुस्तकं मम समीपे अस्ति। पुस्तकस्य नाम मणिखा। उत्तमम्। उद्यानस्य समीपे बालकः क्रीडति। वृक्षस्य उपरि पक्षिणः सन्ति। मम गृहस्य नाम सुष्मजा। समीचीनम्। कर्नाटकराज्यस्य समीपे तमिळ्नाडुराज्यम् अस्ति। भारतस्य दक्षिणतः कन्याकुमारी अस्ति। विद्यालयस्य समीपे उद्यानम् अस्ति। समीचीनम्। भवान् वदतु। मम अङ्कनीपेटिकायाः नाम नटराजः। मम मित्रस्य समीपे एकं पुस्तकम् अस्ति। गुरोः आज्ञां पालयतु। अहं शिवस्य भक्तः अस्मि। समीचीनम्। गङ्गायाः जलं पवित्रम्। नारिकेलवृक्षस्य उपयोगाः अधिकाः। रामस्य वर्णः अतिसुन्दरः। उत्तमम्। नद्याः जलं शीतलम्। पुष्पस्य सुगन्धः मनोहरः। कवेः काव्यं चारुतरम् अस्ति। समीचीनम्। भवन्तः सर्वेपि उत्तमानि वाक्यानि उक्तवन्तः। इदानीं पुनरपि कानिचन वाक्यानि वदन्तु यत्र षष्ठीविभक्तेः बहुवचनरूपाणि सन्ति। भवती वदतु। बालकानां वार्तालापं शृणोतु। पत्राणां गणनां करोतु। भोजः कवीनां पुरस्कारं करोति। गोपः धेनूनां पालनं करोति। उत्तमम्। नदीनां समीपे सिकताः भवन्ति। बालकानां चेष्टा अधिका। बालिकानां चेष्टा अत्यधिका। पर्वतानां समीपे आश्रमाः सन्ति। पाण्डवानां गुरुः द्रोणाचार्यः। बालिकानां पुस्तकानि तत्र सन्ति। सज्जनानां रक्षकः भगवान्। उत्तमम्। वने वृक्षाणां समूहः अस्ति। मम समीपे पुस्तकानां सङ्ग्रहः अस्ति। नगरे पत्रकाराणां सम्मेलनं भवति। उत्तमम्। नगरे वाहनानां सम्मर्दः अधिकः। सैनिकानां कार्यं श्रमदायकम्। वृक्षाणाम् उपरि खगाः सन्ति। उत्तमम्। मनुष्याणां चातुर्यं महत्। सर्वे मित्राणां गृहाणि गच्छन्ति। छात्राणां समीपे पुस्तकानि सन्ति। देवानां राजा इन्द्रः। उत्तमम्। अत्र एकम् अभ्यासपत्रम् अस्ति। तस्य साहाय्येन पुनः अभ्यासं कुर्मः। स्वागतकारिणी जनाः स्वागतं करोति। अत्र वाक्यम् अस्ति। भवन्तः वदन्तु स्वागतकारिणी जनानां स्वागतं करोति। वदन्तु। स्वागतकारिणी जनानां स्वागतं करोति। पंडितः ग्रन्थानां रचनां करोति। वनपालकः वृक्षाणां रक्षणं करोति। दुर्जनाः सज्जनानां वञ्चनं कुर्वन्ति। वञ्चनं कुर्वन्ति। पुनः वदन्तु। दुर्जनाः सज्जनानां वञ्चनं कुर्वन्ति। कृष्णः शिष्टानां परिपालकः। भवान् ज्येष्ठानां वचनम् अनुसरतु। मालाकारः पुष्पमालानां ग्रथनं करोति।
लक्षणं वञ्चनं वचनम् एतानि ल्युडन्तानि रूपाणि। एतेषां प्रयोगं यदा कुर्मः तदा षष्ठी विभक्तिः भवति। एतदर्थम् एकम् अभ्यासं पुनः कुर्मः। वयं शुकाः पालनं कुर्मः अस्ति। भवन्तः वयं शुकानां पालनं कुर्मः इति वदन्तु। वदन्तु। मयूराः मीनाः वृषभाः शशाः अश्वाः कपोताः बिडालाः अत्र दर्शनं भवति। दर्शनम् इत्यपि ल्युडन्तं रूपम् अस्ति। एतस्य प्रयोगे अपि षष्ठी विभक्तिः भवति। भवन्तः पुनः वाक्यानि वदन्तु। वने सिंहाः दर्शनं भवति। अहं वदामि, भवन्तः वदन्तु। भल्लूकाः व्याघ्राः सर्पाः वानराः गजाः रचनम, रक्षणम आदि ल्युडंत रूप हैं। जब इनका प्रयोग किया जाता है तब उससे पहले षष्ठी विभक्ति का प्रयोग होता है। जैसे कविः काव्यानां रचनम करोति। षष्ठी विभक्तेः द्विवचनरूपम् एवं भवति। वृक्षस्य एकवचनं रूपं, वृक्षयोः द्विवचनं रूपं, ग्रामस्य वित्तकोशस्य आपणस्य मित्रस्य मालायाः मालयोः वदन्तु। बालायाः लतायाः सख्याः सख्याः सख्योः घट्याः नार्याः कवेः कव्योः कवेः कपेः शम्भोः शम्भोः शिशोः शिश्वोः शिशोः जन्तोः पशोः। समीचीनं। भवन्तः रूपाणि सम्यक् ज्ञातवन्तः। वाक्यप्रयोगः एवं भवति। यथा रामस्य पुत्रयोः नाम लवः कुशः। कालिदासस्य महाकाव्ययोः नाम रघुवंशं कुमारसम्भवं च।
शिवस्य पुत्रयोः नाम गणेशः सुब्रह्मण्यः च। शिवस्य पत्न्योः नाम गंगा गौरी च। इदानीं भवन्तः वाक्यानि वदन्तु यत्र षष्ठी विभक्तेः द्विवचनम् अस्ति। भवान् वदतु। उद्यानयोः मध्ये मार्गः अस्ति। लेखकयोः पुरस्कारः भवति। लेखकयोः पुरस्कारः भवति। उत्तमम्। सेनयोः मध्ये युद्धं प्रचलति। भवती वदतु। सख्योः कोलाहलं शृणोतु। बालिकयोः नाम अहं जानामि। उत्तमम्। पत्न्योः कलहं निवारयति। गृहयोः मध्ये स्थलमेव नास्ति। उत्तमम्। पाण्डवानां युधिष्ठिरः ज्येष्ठः। पाण्डवानां युधिष्ठिरः ज्येष्ठः। नदीनां गंगा पवित्रा। अत्र पाण्डवानां नदीनाम् इति षष्ठी विभक्तेः बहुवचनरूपम् अस्ति। एतस्याः षष्ठेः निर्धारणे षष्ठी इति वदन्ति। यथा नारीणां शकुन्तला सुन्दरी, दशरथस्य पुत्राणां रामः ज्येष्ठः, कवीनां कालिदासः श्रेष्ठः। इदानीं भवन्तः एतादृशानि वाक्यानि वदन्तु। भवान् वदतु। संस्कृतीनां भारतीय संस्कृति सनातनी। कवीनां वाल्मीकिः आदिकविः। उत्तमम्। पशूनां सिंहः राजा। पक्षिणां मयूरः मनोहरः। पुष्पाणां कमलं सुन्दरम्। फलानाम् आम्रफलं मधुरम्। उत्तमम्। नाटकानाम् अभिज्ञानशाकुन्तलं रम्यम्। समूह से किसी एक को अलग दर्शाने पर षष्ठी विभक्ति का प्रयोग होता है। जैसे पांडवानां युधिष्ठिरः ज्येष्ठः। वयम् इदानीम् एकं सुभाषितं शृणुमः। तदेवास्य परं मित्रं यत्र संक्रामति द्वयम् दृष्टे सुखं च दुःखं च दृष्टे सुखं च दुःखं च प्रतिच्छाया इव दर्पणे प्रतिच्छायेव दर्पणे तदेवास्य परं मित्रं यत्र संक्रामति द्वयम् दृष्टे सुखं च दुःखं च दृष्टे सुखं च दुःखं च प्रतिच्छायेव दर्पणे प्रतिच्छायेव दर्पणे। सुहृत् कीदृशः भवेत् इति अस्मिन् श्लोके सुभाषितकारः एवं वर्णयति। वयं यदि सुखिनः स्याम तदा तत् सुखं मित्रस्य मुखे दृश्येत। यदि वयं दुःखिनः स्याम सः दुःखभावः अपि मित्रस्य मुखे
प्रकटीभवेत्। एवं सुखं दुःखं च मित्रस्य मुखे प्रकटीभवेत्। यथा दर्पणे स्पष्टं मुखं दृश्यते तद्वत् अस्माकं दुःखम् अस्माकं सुखं च मित्रस्य मुखे स्पष्टतया दृश्येत। अस्माकं सुखे तस्य समभागः भवेत्, तथैव दुःखे अपि समभागः भवेत्। सः एव वास्तविकः सुहृत् इति कथ्यते। सुभाषित का अर्थ। सच्चे मित्र के लक्षणों का विवरण इस सुभाषित में किया गया है। जब हम सुखी होते हैं तब जिसके मुख में भी सुख दिख पड़ता है, और जब हम दुखी होते हैं तब जिसका मुख दुखी दिखाई पड़ता है, वे ही सच्चे मित्र हैं। अहमिदानीम् एकां कथां कथयामि, सावधानं शृण्वन्तु। कदाचित् देवराजः इन्द्रः असुरवधार्थं वराहरूपं धृतवान्। तदा एकां वराहीं परिणीतवान्। तस्याः गर्भात् अनेके पुत्राः अभवन्। असुरवधं कृतवान्, तथापि सः वराहरूपं त्यक्तुं न इष्टवान्। तैः सह मलिने पंके आनन्देन जीवनं कुर्वन् आसीत्। इन्द्रस्य तादृशीं दुर्दशां दृष्ट्वा सर्वे देवाः खिन्नाः। ते इन्द्रसमीपम् आगत्य उक्तवन्तः, भोः, भवान् इन्द्रः अस्ति, देवानां राजा अस्ति। त्रयः लोकाः अपि भवतः शासने नियन्त्रिताः सन्ति। तथापि अस्मिन् मलिने पंके एवं कथं वसति? अतः वराहरूपं परित्यज्य स्वर्गलोकम् आगच्छतु इति। तत् श्रुत्वा देवेन्द्रः हसन् उक्तवान्, देवाः, भवन्तः वृथा प्रयत्नं न कुर्वन्तु। अहं विनयेन प्रार्थये यत् एतदेव मम स्वर्गसुखं ददाति। अतः पुनः भवन्तः मां स्वर्गलोकम् आगच्छतु इति मा पीडयन्तु। अस्मिन् पंके एव अहं स्वर्गसुखम् अनुभवामि, परमां शान्तिम् अनुभवामि। अतः स्वर्गसुखस्य अपेक्षा मम नास्ति। यावत्पर्यन्तं मम पत्नी पुत्राः जीवन्ति तावत्पर्यन्तम् अस्मिन्नेव पंके अहं स्वर्गसुखम् अनुभवामि। अतः मम स्वर्गसुखस्य अपेक्षा एव नास्ति, भवन्तः प्रतिगच्छन्तु इति। इन्द्रस्य वचनं श्रुत्वा देवाः किंकर्तव्यतामूढाः जाताः। अतः ते प्रतिगतवन्तः। इन्द्रस्तु स्वस्य देवेन्द्र पदवीं न स्मृतवानेव। सः वराहरूपी सन् तत्रैव सुखम् अनुभवन् स्थितवान्। एवं बहूनि दिनानि व्यतीतानि। इन्द्रः तु स्वर्गलोकं न गतवानेव। तदा देवाः सर्वे अपि एकम् उपायं चिन्तितवन्तः। ते एकैकशः वराह पुत्रान् अपि मारितवन्तः। अन्ते तां वराहीमपि मारितवन्तः। यदा सा वराही मृता अभवत् तदा वराहरूपी इन्द्रः अत्यन्तं विलापं कृतवान्। एतद् द्रष्टुम् अशक्ताः देवाः इन्द्रस्य वराह शरीरमपि खण्डविखण्डं कृतवन्तः। यदा वराह रूपं नष्टम् अभवत् तदा इन्द्रः बहिः आगत्य उच्चैः हसितवान्। सः उक्तवान्, अहो, कीदृशं दुष्टं स्वप्नं दृष्टवान् अहम्। अहं सहस्राक्षः इन्द्रः अस्मि, तथापि वराह जन्म एव श्रेष्ठम् इति मन्यमानः अहं मायाक्रान्ते पतितः आसम्। अतः सर्वे लोकाः अपि वराह जन्म एव प्राप्नुवन्तु इति अहम् इष्टवान्।
भवन्तः सर्वे मम मायाक्रान्तं दूरीकृतवन्तः। अतः अहं सर्वेषाम् अपि कृतज्ञः अस्मि इति। एवमेव पुरुषः प्रकृत्या सह मिलितः सन् स्वस्य नित्यानन्दस्वरूपं विस्मृत्य अशाश्वते पार्थिवानन्दे मुग्धः भवति। अहो दुर्जयं मायाजालम्। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।